बोलो गुरुदेव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद् भागवत षष्ठ स्कंद चल रहा है। आज है 6वां अध्याय, अथ 6ठो अध्यायः। श्रीशुक उवाच। ततः प्राचेत सोऽशिक्न्याम् अनुनीतः स्वयंभुवा षष्ठीं सज्जनयामास दुहितृपितृवत्सलाः दशधर्माय कायेन्दो विसतृणवदत्तवान् भूताङ्गिरः कृशास्त्रेभ्यो द्वे तार्क्ष्याय चापराः नामधेयान्यमूषां त्वं सापत्यानां च मे शृणु यासां प्रसूतिप्रसवैर्लोका आपूरितास्त्रयः भानुर्लम्बा ककुद्यामिर्विश्वासाद्या मरुत्वती वशुर्मुहूर्ता संकल्पा धर्मपत्न्यः सुतान् शृणु भानोऽस्ति देवऋषभ इन्द्रसेनस्ततो नृप विद्युत् आसील्लम्बयास्ततश्चस्तनत्यर्णवः ककुदः सङ्कटस्तस्य कीकटस्तनयो यतः भवो दुर्गाणि यामेयः स्वर्गो नन्दिस्ततो भवत् विश्वे देवास्तु विश्वाय अप्रजास्तान् प्रचक्षते साध्यो गणश्च साध्याय अर्थसिद्धिस्तु तत्सुतः मरुत्वाश्च जयन्तश्च मरुत्वत्या बभूवतुः जयन्तो वासुदेवांश उपेन्द्र इति यं विदुः मुहूर्तिका देवगणा मुहूर्तायाश्च जज्ञिरे ये वै फलं प्रयच्छन्ति भूतानां स्वस्वकालजं सङ्कल्पायास्तु सङ्कल्पः कामः सङ्कल्पजः स्मृतः वसवोष्टौ वसोः पुत्रास्तेषां नामानि मे शृणु द्रोणः प्राणो ध्रुवोऽर्कोऽग्निर्दोषो वास्तुर्विभावसुः द्रोणस्याभिमतेः पत्न्या हर्षशोकभयादयः प्राणस्योर्जस्वती भार्या सह आयुः पुरोजवः ध्रुवस्य भार्या धरणिर्सूतविविधाः पुरः अर्कस्य वासना भार्या पुत्रास्तर्षादयः स्मृतः अग्निर्भार्या वशोर्धारा पुत्रा द्रविणकादयः स्कन्दश्च कृत्तिका पुत्रो ये विशाखादयस्ततः दोषस्य शर्वरी पुत्रः शिशुमारे हरेः कला वास्तोराङ्गिर्षिपुत्रो विश्वकर्मा कृतिपतिः ततो मनुश्चाक्षुषो अभूद्विश्वे साध्या मनोसुताः विभावशोरसूताशा व्युष्टं रोचिषमातपम् पञ्चयामोऽथ भूतानि येन जागृति कर्मसु सरूपाशूतभूतस्य भार्या रुद्राश्च कोटिशः रैवतोजो भवो भीमो वाम उग्रो वृषाकपिः अजैकपादहिर्बुद्ध्यन्यो बहुरूपो महानती रुद्रस्य पार्षदाश्चान्ये घोराः प्रेतविनायकाः प्रजापतेरङ्गिरसः स्वधा पत्नी पितृनथः अथर्वाङ्गिरसं वेदं पुत्रत्वे चाकरोत्सति कृशासोर्चिषि भार्यायां धूमकेतुं जीजनत्
धिषणायां वेदशिरो देवलं व्यूनं मनुं तार्क्ष्यस्य विनता कद्रुः पतङ्गीयामिनीति च पतङ्गसूतपतगान्यामिनी सलभानथ सुपर्णासूतगरुणं साक्षात् यज्ञेशवाहनं सूर्यसूतमनुरूं च कद्रुनागाननेकषः कृत्तिकादीन् नक्षत्राणीन्दो पत्न्यस्तु भारत दक्ष शापात्सोनपत्यस्तासु यक्षं ग्रहार्दितः पुनः प्रसाद्य तं सोमः कलालेभे छेदिताः शृणुनामानि लोकानां मातॄणां शङ्कराणि च मुनिः क्रोधवशात् ताम्रा सुरभिः शर्मातिमिः तिमिर्यादो गणा आसन् स्वापदः शर्माश्रुतः सुरभिर्महिषा गावो ये चान्ये द्विषफा नृप ताम्रायाः गृध्राद्या मुनेरप्सरसां गणाः दन्दशूकादयः सर्पा राजन् क्रोधवशात्मजाः इलाया भूरुहाः सर्वे यातु धानाश्च शौरसाः अरिष्टायास्तु गन्धर्वाः काष्ठाया द्विषफेतराः सुतादनोरे कष्टिस्तेषां प्राधानिकान् शृणु विमूर्धा शम्बरोरिष्टो हयग्रीवो विभावशुः अयो मुखशङ्कुशिराः स्वर्भानुः कपिलोरुणः पुलोमा वृषपर्वा च एकचक्रोऽनुतापनः धूम्रकेशो विरूपाक्षो विप्रचित्तिश्च दुर्जयः विमूर्धा शम्बर अरिष्ट अर्थ पढ़ दिया। स्वर्भानो सुप्रभां कन्याम् उवाच नमुचिः किल वृषपर्वणस्तु शर्मिष्ठां ययातिर्नाहुषो बली वैश्वानरसुतायाश्च चतस्रुचारुदर्शनाः उपदानविहशिरा पुलोमा कालिका तथा उपदानवी हिरण्याक्षः क्रतुर्हयशिरां नृप पुलोमां कालकां च द्वे वैश्वानरसुते तुकः उपयेमेथ भगवान् कश्यपो ब्रह्मचोदितः पौलोमाः कालकेयाश्च दानवा युद्धशालिनः तयोः षष्टिसहस्राणि यज्ञघ्नास्ते पितुः पिता जगान स्वर्गतो राजन् नेक इन्द्र प्रियङ्करः विप्रचित्तिः सिंहिकायां शतं चैकं जीजनत् राहुज्येष्ठं केतुशतं ग्रहत्वं य उपागताः अथातः सूर्यतां वंशो योदितेरुनुपूर्वशः यत्र नारायणो देवः स्वांसेनावातरद्विभुः विवस्वानर्मय अर्यमा पूषा त्वष्टाथ सविता भगः धाता विधाता वरुणो मित्रः शत्रु उरुक्रमः विवस्वतः श्राद्धेवं संज्ञासूयत वै मनुं मिथुनं च महाभागा यमं देवं यमी तथा सैव भूत्वाथ बड़वा नास्यत्यो शुशुवे भुवि छायासनैश्चरं लेभे सावर्णिं च मनुं ततः कन्यां च तपतीं या वै बभ्रे संवरणं पतिम् अर्यम्णो मातृका पत्नी तयोश्चर्षणयः सुताः यत्र वै मानुषी जातिर्ब्रह्मणा चोपकल्पिता
पूषानपत्यः पिष्टादो भग्नदन्तो भवत्पुरा यो असौ दक्षाय कुपितं जहास बिभ्रद्विजा त्वष्टुर्दैत्यात्मभजा भार्या रचनानां कन्यका सन्निवेशस्तयोर्जज्ञे विश्वरूपश्च वीर्यवान् तं वव्रिरे सुरगणा स्वश्रियं द्विषतामपि विमतेन परित्यक्ता गुरुणाङ्गिरसेन यत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे षष्ठोऽध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ सप्तमोऽध्यायः। श्रीराजोवाच कस्य हेतु परित्यक्ता आचार्येणात्मनः सुराः एतदाचक्षु भगवन् शिष्याणां क्रमं गुरौ। श्रीबादरायणी उवाच इन्द्रस्त्रिभुवनैश्वर्ये मदोल्लङ्घितसत्पथः मरुद्भिर्विशुभिरुद्रैरादित्यैर्रिभुभिर्नृप विश्वे देवैश्च साध्यैश्च नासत्याभ्यां परिश्रितः सिद्धचारणगन्धर्वैर्मुनिभिर्ब्रह्मवादिभिः विद्याधराप्सरोभिश्च किन्नरैः पतगोर्गैः निषेव्यमाणो मघवान् स्तूयमानश्च भारत उपगीयमानो ललितम् आस्थानाध्यासनाश्रिताः पाण्डुरेणात्पत्रेण चन्द्रमण्डलचारुणा युक्तश्चान्यैः पारमेष्ठ्यैश्चामराव्यजनादिभिः विराजमानः पौलोम्या सार्धासनया भृशम् स यदा परमाचार्यं देवानात्मनश्चहा नाभ्यनन्दत् सम्प्राप्तं प्रत्युत्थानाशनादिभिः वाचस्पतिं मुनिवरं सुरासुरनमस्कृतं नोच्चालासनादिन्द्रः पश्यन्नपि सभागतम् ततो निर्गत्य सहसा कविराङ्गिरसः प्रभुः आययौ स्वगृहं तूष्णीं विद्वान् श्रीमद्विक्रियां तर्ह्येव प्रतिबुध्येन्द्रो गुरुहेलनमात्मनः गर्हयामास सदसि स्वयमात्मानम् आत्मना अहो बत मया साधु कृतं वै दभ्रबुद्धिना यन्मयैश्वर्यमत्तेन गुरुः सदसि कात्कृतः को ग्रध्येत पण्डितो लक्ष्मीं त्रिपिष्टपतेरपि ययाहमासुरं भावं नीतोऽद्य विबुधेश्वरः यः पारमेष्ठ्यं धिषणमधि तिष्ठन्न किञ्चन प्रत्युत्तिष्ठेदिति ब्रूयुर्धर्मं तेन परं विदुः तेषां कुपथ दृष्टॄणां पततां तमसि ह्यदः ये श्रद्धयुर्वचस्ते वै मज्जन्त्यश्मप्लवायुः अथाहं राचार्यं गाधधिषणं द्विजम् अथाहमम् आचार्यम् अगाधधिषणं द्विजं प्रसादयिष्ये निषठः शीर्ष्णा तच्चरणं स्पृशन् एवं चिन्तयतस्तस्य मघोनो भगवान् गृहात् बृहस्पतिर्गतो द्रष्टां गतिमध्यात्ममायया गुरोर्नाधिगतः संज्ञां परीक्षन् भगवान् स्वराट् ध्याययन् धिया सुरैर्युक्तः शर्मणा लभतात्मनः तच्छ्रुत्वा
त्वैवासुराः सर्व आश्रित्योषन्नसम्मतं देवान् प्रत्युद्यमं चक्रुर्दुर्मदा आततायिनः तैर्विसृष्टेषु भिस्तीक्ष्णैर्निर्भिन्नाङ्गुरुबाहवः ब्रह्माणं शरणं जगमुः सहेन्द्रानतकन्धराः तास्तथा व्यर्दितान् वीक्ष्य भगवानात्मभूरजः कृपया परया देव उवाच परिशान्त्वयन्। श्री ब्रह्मोवाच अहो बत सुरश्रेष्ठा ह्यभद्रं वः कृतं महत् ब्रह्मिष्ठं ब्राह्मणं दान्तम् ऐश्वर्यान्नाभ्यनन्दत तस्यायं मनस्य यासीत् परेभ्यो वः पराभवः प्रक्षीणेभ्यः स्ववैरिभ्यः समृद्धानां च यत्सुराः मघवन्द्विषतः पश्य प्रक्षीणान् गुर्वतिक्रमात् सम्प्रत्युपचितान् भूयः काव्यम् आराध्य भक्तितः आददीरन्निलयनं ममापि भृगुदेवताः त्रिपिष्टपं किं गणन्यत्ये वेदमन्त्रा भृगूणाम् अनुशिक्षितार्थाः त्रिपिष्टपं किं गणयत्र भेद्ये मन्त्रा भृगूणामनुशिक्षितार्थाः न विप्रगोविन्दगवीश्वराणां भवन्ति भद्राणि नरेश्वराणां तद्विश्वरूपं भजतासु विप्रं तपस्विनं त्वाष्ट्रम् अथात्मवन्तं सभाजितोऽर्थांस विधास्यते वो यदि क्षमेष्वधमुतास्य कर्म। श्री शुक उवाच त एव मुदिता राजन् ब्रह्मणा विगतज्वराः ऋषिं त्वाष्ट्रमुपव्रज्ये परिष्वज्येदम् अब्रुवन्। श्रीदेवाः ऊचुः वयं ते तिथयः प्राप्ता आश्रमं भद्रमस्तु ते कामः सम्पाद्यतां तात पितॄणां समयोचितः पुत्राणां हि परो धर्मः पितृशुश्रूषणं सताम् अपि पुत्रवतां ब्रह्मन् किमुत ब्रह्मचारिणाम् आचार्यो ब्रह्मणो मूर्तिः पिता मूर्तिः प्रजापतेः भ्राता मरुत्पतेर्मूर्तिर्माता साक्षाक्षितेस्तनुः दयाया भगिनी मूर्तिर्धर्मस्यात्मा तिथिः स्वयम् अव्यागतो मूर्तिः सर्वभूतानि चात्मनः तस्मात् पितॄणामार्तिं परपरावभं तपसापनयस्तात् सन्देशं कर्तुमर्हसि वृणीमहे त्वोपाध्यायं ब्रह्मिष्ठं ब्राह्मणं गुरुं यथाञ्जसा विजेष्यामः सपत्नास्तौ तेजसा न गर्हयन्ति हीर्थेषु यविष्ठाङ्घ्रविवादनं छन्दोभ्योऽन्यत्र न ब्रह्मन् वयोज्येष्ठस्य कारणम्। श्री ऋषिरुवाच अभ्यर्थितः सुरगणैः पौरहित्ये महातपाः स विश्वरूपस्थानाः प्रसन्नः श्लक्ष्णया गिरा। श्री विश्वरूप उवाच विगर्हितं धर्मशीलैर्ब्रह्मवर्चोपव्ययं कथं नु मद्विधो नाथा लोकेशैर्भियाचितं प्रत्याख्यास्यति तच्छिष्यः स एव स्वार्थ उच्यते।
अकिञ्चनानां हि धनं शिलोचनं तेनेह निर्वर्तितसाधुसत्क्रियाः कथं विगर्ह्यं न करोम्यधीश्वराः पौरोधशं हृष्यति येन दुर्मतिः तथापि न प्रतिब्रूयां गुरुभिः प्रार्थितं कियत् भवतां प्रार्थितं सर्वं प्राणैरर्थैश्च साधये। श्रीबादरायणी उवाच। तेभ्य एवं प्रतिश्रुत्य विश्वरूपो महातपाः पौरोहित्यं व्रतश्चक्रे परमेण समाधिना सुरद्विषां श्रियं गुप्तां मौशनस्यापि विद्यया आच्छिद्यान् महेन्द्राय वैष्णव्या विद्यया विभुः यया गुप्तः सहस्राक्षो जिज्ञेशुरचमुर्विभुः तां प्राह स महेन्द्राय विश्वरूप उदारधि। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे सप्तमो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविन्दं तुभ्यमेव समर्पयेत्।